जब तक मंत्र खत्म नहीं ओम हरि ओम हरि ओम स्वस्ति न इंद्र वेदस्रवाः स्वस्ति न गोका विश्ववेदा स्वस्ति न त्राच्यो आर्चानेमिः स्वस्ति नः बृहस्पतिर्दधातु प्रेषदस्वां मारुतः प्रेषामि मातरा सोमं यवानो विधते स जगमयः अग्निर्वजिः वा मानवः सोरजाग्यः विश्वेनो देव अवसाग्यमनिः भाद्रं कन्यभिः श्रियामदेवमधाद्रं वाक्य वाक्यविहरजात्रा इति रङ्गसनतुस्तवं सकमेन्नो सदो आन्तिदेवः यात्राः नाश्चक्रः जरा सनतनु नाम गोत्रा स यतः पितरे भवन्